श्रीमद् वाल्मीकि रामायणं सुंदरकांडं पंचत्रिंशः सर्गः। तां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वमिदं मधुरया गिरा। क्व ते रामेण संसर्गे कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागमः। यानि रामस्य चिह्नानि लक्ष्मणस्य च वानर तानि भूयः समाचक्ष्व न मां शोकः समाविशेत्। ईदृशं तस्य संस्थानं रूपं तस्य च कीदृशं कथमूरु कथं बाहु लक्ष्मणस्य च शंसमे। एवमुक्तस्तु वैदेह्य हनुमान् मारुतात्मजः ततो रामं यथा तत्त्वम् आख्यातुमुपचक्रमे। जानन्ति बत दिष्ट्या मां वैदेही परिपृच्छसि। भर्तुः कमलपत्राक्षी संस्थानं लक्ष्मणस्य च यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षि वदत शृणुतानि मे। रामः कमलपत्राक्षः पूर्णचन्द्रनिबाननः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। तेजसा नित्यसङ्काशः क्षमया पृथिवी समः बृहस्पति समो बुद्ध्या यशसा वाम वासवोपमः। रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः। रामो भामिनि लोकस्य चातुर्वर्ण्यस्य रक्षिता मयार्दानां च लोकस्य कर्ता कारयिता च सः। अत्युष्माणाचितोत्यर्थं ब्रह्मचर्यव्रते स्थितः साधूनामुपकारज्ञः प्रवारज्ञश्च कर्मणां राजनीत्यां विनीतश्च ब्राह्मणानामुपासकः। ज्ञानवान् शीलसम्पन्नो विनीतश्च परन्तपः। यजुर्वेदनिवीतश्च वेदविद्भिः सुपूजितः। धनुर्वेदे च वेदे च वेदाङ्गेषु च निष्ठितः। विपुलां सो महाबाहुः कम्बुग्रीवशुभाननः गूढजत्रुसुतां राक्षो रामो नाम जनैः श्रुतः। दुन्दुभिस्तव निर्घोषः स्निग्धवर्णः प्रतापवान् समश्च सुविभक्ताङ्गो वर्णं श्यामं समाश्रितः। त्रिस्थिरस्त्रिप्रलम्बश्च त्रिसमस्त्रिषु चोन्नतः त्रिताम्रास्त्रिषु च स्निग्धौ गम्भीरस्त्रिषु नित्यशः। त्रिवली मां रुयवनतश् चतुर्व्यङ्गस्त्रिशीर्षवान् चतुष्कलश्च चतुर्लेखश् चतुष्किष्कुश्चतुस्समः चतुर्दश समद्वन्द्वश्च चतुर्दंशश्चतुर्गतिः महोष्टम हनुनासश्च पञ्चस्निग्धो अष्टवंशवान् दशपद्मो दशब्रह्म त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुस्त्रिभिर्व्याप्नोति राघवः। सत्यधर्मरतः श्रीमान् सङ्ग्रहानुग्रहेतरतः देशकालविभागज्ञः सर्वलोकप्रियं वदः। भ्राता चास्य च द्वैमात्रः सौमित्रीरमितप्रभः अनुरागेण रूपेण गणैश्चापि तथाविधः।
ससुवर्ण छवि श्रीमान राम श्यामो महायशाः ताहुबौ नरशार्दूलो त्वद्दर्शन कृतोत्सवौ विचिन्वन्तौ महीं कृत्स्ना अस्माभिः सह संगतौ त्वामेव मार्गमाणौतौ विचरन्तौ वसुन्धरां ददर्शतु मृगपतिं पूर्वजेनावरोपितं ऋष्यमूकस्य मूले तु बहुपादपसङ्कुले भ्रातुर्भयात् मासीनं सुग्रीवं प्रियदर्शनं वयं च हरिराजं तं सुग्रीवं सत्यसङ्ग्रम सङ्गरं परिचर्यामहे राज्यात् पूर्वजेनावरोपितं ततस्तौ क्षीरवसनौ धनुः प्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ सतौ दृष्ट्वा नरव्याघ्रौ दन्विनौ वानरर्षभः अभिप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरम् तावहं पुरुषव्याघ्रौ सुग्रीववचनात्मप्रभू रूपलक्षणसम्पन्नौ कृताञ्जलिरूपस्थितः तौ परिज्ञातत्तत्त्वार्थौ मया प्रीतसमन्वितौ पृष्ठमारोप्य तं वेदं तं देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तरो तयोरन्योन्यसम्भाषाद्भृशं प्रीतिरजायत तत्र तौ कीर्तिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तं ततः सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्नेहेतोर् वालिना भ्रात्रा निरस्तं पुरुतेजसा ततस्त्वं नाशजं शोकं रामस्याक्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् सश्रुत्वा वानरेन्द्रस्य लक्ष्मणे नेरितं वचः तदासीन् निष्प्रबोध्यर्थं ग्रहग्रस्त इवांशुमान् ततस्त गात्रशोभिनी रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूतपाः सङ्घृष्टा दर्शयामासुर्गतिं तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवन्त्य वकीर्णानि तस्मिन् विहत चेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तदा तेन देवप्रकाशेन देवेन परिदेवितम् पश्यतस्तानि रुदतस्तां तां यतश्च पुनः पुनः प्रादीपयद्दशरथेस्तदा शोकहुताशनं शायितं च चिरं तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यै कृच्छ्राद्दुग्धापितः पुनः तानि दृष्ट्वा महार्हाणि दर्शयित्वा मुहुर्मुहुः राघव सहसौमित्रिः सुग्रीवे सन्न्यवेशयत् सतवा दर्शनातार्ये राघवः परितप्यते महता ज्वलता नित्यम् अग्निवेन अग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकाश्चिन्ता च राघवम् तापयन्ति महात्मानम् अग्न्यगारविवाग्रयः
तवा दर्शन शोकेन राघव परिचाल्यते। महता भूमिकम्पेन महानिव शिलोचयः काननानि सुरम्याणि नदी प्रस्रवणानि च चरन्न रमिता रतिमाप्नोति त्वामपश्यन् नृपात्मजे। सत्वा मनुज शार्दूलः क्षिप्रं प्रास्यति राघवः समित्र बांधवं हत्वा रावणं जनकात्मजे। सहितौ राम सुग्रीव सुग्रीवा उभाव कुरुतां तदा समयं बालिनं हन्तुं तव चान्वेषणं प्रति। ततस्ताभ्यां कुमाराभ्यां वीराभ्यां सहरीश्वरः किष्किन्धां समुपागम्य वालीयुद्धे निपातितः। ततो निहत्य तरसा रामो वालिनमाहवे हरिसङ्गाणां सुग्रीवमकरोत्पत्तिम्। तामसुग्रीवयोरैक्यं देव्येवं समजायत। हनुमन्तं च मां विद्धि तयोर्दूतमुपागतम्। स्वं राज्यं प्राप्य सुग्रीवः स्वानानीय महाकपीन् त्वदर्थं प्रेषयामास दिशो दश महाबलान्। आदिष्टा वानरेन्द्रेण सुग्रीवेण महौजसः अद्रिराज प्रतीकाशाः सर्वतः प्रस्थिता महीम्। ततस्ते मार्गमाना वै सुग्रीववचनातुराः चरन्ति वसुधां कृत्स्नां वयमन्ये च वानराः। अङ्गदो नाम लक्ष्मीवान् वाली सुधर्महाबलः सूनुर्महाबलः प्रस्थित कपिशार्दूल त्रिभाग बल संवृतः। तेषानो विप्रनष्टानां विन्द्ये पर्वत सत्तमे वृषं शोक परि तानाम् अहोरात्र गणागताः। देवयं कार्य नैराश्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणान् त्यक्तुम् उपस्थिताः। विचिन्त्य गिरिदुर्गाणि नदी प्रस्रवणानि च अनासाध्यपदं देव्याः प्राणान् त्यक्तुं व्यवस्थिताः। ततस्तस्य गिरेर्मूर्ध्नि वयं प्रायमुपास्महे। दृष्ट्वा प्रायोपविष्टाश्च सर्वान् वानरपुङ्गवान् वृषं शोकार्णवे मग्नः पर्यदेवव्यदङ्गतः। तव नाशं च वैदेही वालिनश्च तथावदम्। प्रायोपवेशमस्माकं मरणं च जटायुषः। तेषां न स्वामी सन्देशान् निराशानां मुमूर्षताम्। कार्यहेतोरिहायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट्। श्रुत्वा भ्रातृवदं कोपादिदं वचनमब्रवीत्। यवीयाकेन मे भ्राता हतक्वच निपातितः। एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः। अङ्गदो कथयत्तस्य जनस्थाने महद्वदम्। रक्षसो भीमरूपेण त्वामुद्दिश्य यथार्थतः। जटायोस्तु वदं श्रुत्वा दुःखितः सोरुणात्मजः। तव त्वामाह सवरारोहे वसन्तीं रावणालये। तस्य तद्वचनं श्रुत्वा सम्पाते प्रीतिवर्धनम्। अङ्गदं प्रमुखा सर्वे ततः प्रस्थापिता वयं। विन्ध्यादुत्ताय सम्प्राप्ता सागरस्यान्तमुत्तमम्। त्वद्दर्शने कृतोत्साह हृष्टा पृष्टा प्लवङ्गमाः। अङ्गद प्रमुखा सर्वे विलोपान्तम् उपागताः। चिन्तां जग्मुः पुनर्भीमां त्वद्दर्शन समुत्सुकाः। अताहं हरिसैन्यस्य सागरं
दृश्य सीदतः व्यवधूय भयं तीव्रं योजनानां शतं प्लतः प्लुतः लंका चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वं च शोकनिपीडिता एतत्ते सर्वमाख्यातं यथावृत्तमनिन्दिते अभिभाषस्य मां देवि दूतो दाशरथेरहम् तन्मां रामकृतो योगं त्वन्निमित्तमिहागतं सुग्रीव सचिवं देवि बुद्ध्यस्वपन पवनात्मजं कुशली तव काकुस्थः सर्वशास्त्रभृताम्बरः गुरोराराधने युक्तो लक्ष्मणशुभलक्षणः तस्य वीर्यवतो देवी भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनात् इह असहायेन चरता कामरूपिणा दक्षिणा दिगनुक्रान्ता त्वन्मार्ग विचयैषिणा दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचनाम् शोचताम् अपनेष्यामि सन्तापम् तवादिगमन शासनात् दिष्ट्या हि न मम व्यर्थम् सारारस्येह लङ्घनम् प्राप्स्याम् यहमिदं देवी त्वद्दर्शन कृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वाम् अभिपत्स्यते समुद्रबान्धवं हत्वा रावणं राक्षसाधिपं माल्यवान् नाम वैदेही गिरिनामुत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थे नदीपतेः पुण्ये शम्भव साधनमुद्धरन् यस्याहं हरिणः क्षेत्रे जातो वा तेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थं तु वैदेहि भर्तुरुक्ता मया गुणाः अचिरात्वामितो देवी राघवो नयिता ध्रुवम् एवं विश्वासिता सीता हेतुभिशोककर्षिता उपपन्नैरभिज्ञानैर्दूतम् तमधिगच्छति जतुल अतुलं च गता हर्षं प्रहर्षेण तु जानकी नेत्राभ्यां पक्ष्माभ्यां मुमोचानन्दजं जलं चारु तद्वदनं तस्यात् तस्याम्र शुक्लाय ते क्षणम् अशोभत विशालाक्ष राहुमुक्तैवोडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नान्यतेति सा अतोवाच हनुमान्स्तात् तामुत्तरं प्रियदर्शनाम् एतत्ते सर्वमाख्यातं समाश्वसिः मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते सुरे संयति शम्भसाधने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चत्रिंशः सर्गः।